ॐ ग्लौं गं गणपत्ये नमः श्रीगुरुभ्यो नमः अन्तर्कि नमस्कारं सङ्कटनाशनगणेशस्तोत्रं देवकृतं नमो नमस्ते परमार्थरूपमो नमस्तेखिलिलकारेन्द्रियाणामधिवासिनेऽपि नमो, नमस्ते नमो नमो भूतमयाय तेऽस्तु नमो नमो भूतकृते सुरेश नमो नमः सर्वधियां प्रभोद नमो नमो विश्वलयोद्भवाय नमो नमो विश्वभृतेऽखिलेश नमो नम कारणकारणाय नमो नमो वेदविदामदृश्य नमो नमः सर्ववरप्रदाय नमो नमो वागविचारभूत नमो नमो विघ्ननिवारणाय नमो नमो भक्तमनोरथग्ने नमो नमो भक्तमनोरधग्न नमो नमो भक्तमनोरधेश नमो नमो विश्वविधानदक्ष नमो नमो दैत्यविनाशहेतो नमो नमः सङ्कटनाशकाय नमो नमः कारुणिकोत्तमाय नमो नमो ज्ञानमयाय ते नमो नमो ज्ञानविनाशनाय नमो नमो भक्तविभूतिदाय नमो नमो भक्तविभूतिहन्त्रे नमो नमो भक्तविमोचनाय नमो नमो भक्तविभन्दनाय नमो नमस्ते प्रविभक्तमूर्ते नमो नमस्तत्त्वविबोधकाय नमो नमस्तत्त्वविदुत्तमाय नमो नमस्ते नमस्तेऽखिलकर्मसाक्षिणे नमो नमस्ते गुणनायकाय इति श्रीगणेशपुराणे उपासनाखण्डे చేవకృత సంకష్టనాశన గణేష స్తోత్రం సంపూరిణం ఇప్పటి వరకు ఈ వీడియో విన్నందుకు ధన్యవాదాలు ఇలాంటి వీడియోల కోసం మా ఛానల్ను సబ్స్క్రైబ్ చేసుకోండి అలాగే ఈ వీడియో మీకు నచ్చినట్లయితే లైక్ చేయండి బెల్ బటన్ని యాక్టివేట్ చేసుకోండి